समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्धमाख्यो द्रुहिणश्चाय भवस्तदीयवाच धृतसर्गरसो निसर्गरम्यं भगवंस्त्वाम् अयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्री दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगात्कर्दमम् आगति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमतः व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवासीत् निजभद्रगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वम् अजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्. श्री गुरुवायूरप्प शरणम्.